हमास इत्यातंकवादी संघटनस्य इज़राइल देशम आलक्ष्य कृते आक्रमणे मृतकानां संख्या जाता सार्ध द्विशततः अपि अधिका। इज़राइल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्येतेन उद्घुष्टं हमास इत्येतस्य नाशाय स्वसामर्थ्यं सकलं संयोजयिष्यामः इति। हमास इत्यातंकवादी संघटनस्य इज़राइल देशम आलक्ष्य विहितात् आक्रमणात् पश्चात् संयुक्तराष्ट्रस्य सुरक्षा परिषदि अद्य विशिष्टं चर्चा सत्रस्य अनुष्ठानमस्ति विनिर्धारितम्। भारतीय वायुसेनायाः अद्य 190वां स्थापना दिवसः। अत्रावसरे प्रयागराजे राफेल मिराज सुखोई तेजस इत्येभिः योद्धृविमानैः वायवीयं वैभवं भव्यतया प्रदर्श्येत। सिक्किम राज्ये अकस्मात् आगतेन जलप्लवेन जातां क्षतिस्थितिं समीक्षितुम् अन्तर्मन्त्रालयीया समितिः अद्य राज्यस्य यात्रायै सिद्धा। तावत् राज्ये जलप्लवकारणेन मृतकानां संख्या समेध्य 30 सञ्जाता, अनेके च साम्प्रतमपि लुप्ताः। बेङ्गलूरुनगरस्य अट्टिबेले स्थले एकस्मिन् आग्नेयक्रीडनकहट्टे अग्निकाण्डं दुरापन्नम्। 13 श्रमिकाः तत्र मृताः। राज्यप्रशासनेन अन्वेषणाय आदिष्टम्। एकोनविंशीयानाम् एशिया क्रीडानां समापनमद्य चीनदेशस्य हाङ्गझूनगरे भारतेन कृतं स्वकीयं सार्वकालिकं श्रेष्ठप्रदर्शनम्। क्रीडामहाकुम्भे एतस्मिन् भारतेन स्वायत्तीकृतानि 28 स्वर्णपदकानि समेत्य 70 पदकानि। अन्ताराष्ट्रिय क्रिकेट् परिषद विश्वचषक प्रतियोगितायाम् अद्य भारतस्य सामुख्यम् आस्ट्रेलिया दल विरुद्धम्। चेन्नई नगरस्य क्रीडाङ्गणे अवतरिष्यति अद्य भारतीयं दलम्। ह्यः तावत् बांग्लादेशेन अफगानिस्तान दलम् अथ दक्षिणाफ्रिका दलेन श्रीलंका दलं पराजित्य स्वस्वाभियानस्य कृतः विजयेन समारम्भः। अभिवादे, अहमस्मि नारायणदत्तमिश्रः, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। हमास इत्यातंकवादी संघटनेन इज़राइल देशे आक्रमणं कृतम्। इज़राइल देशस्य रक्षा मन्त्रालयेन अपि आतंकिनां स्वदेशे प्रवेशस्य पुष्टिः कृता। एतदतिरिक्तं इज़राइल देशे शतशः क्षेपणी प्रहारः अपि जातः। इज़राइल सैन्यदलेन घोषितं यत् गाजा क्षेत्रतः इज़राइल देशे पलेस्टीन देशस्य अनेके उग्रवादिनः प्रविष्टाः सन्ति। तावत् सीमा क्षेत्रेषु निवसतः जनान् उद्दिश्य इज़राइले सैन्येन तान् तान् गृहेषु एव स्थातुं निर्देशः दत्तः, यतः एतेन आक्रमणेन तत्र 250+ जनाः मारितं गताः सन्ति। तावत् आक्रमणस्य प्रतीकारे इज़राइल देशेन गाजा क्षेत्रे युद्धस्य घोषणा कृता अस्ति। वस्तुतः एतत् सूच्यते यत् तत्र इज़राइल देशे विमानस्थानकानि अन्यानि अपि सैन्यस्थात्रादीनि 5,000 क्षेपणीभिः लक्ष्यीकृतानि अभवन्। अतैव इज़राइल देशस्य रक्षामन्त्री आरक्षित सैन्यदलानि अपि सज्जीकारितवान्। ततः इज़राइल सैन्येन गाजा क्षेत्रे प्रबलं योद्धृविमानाक्रमणं विहितम् इत्यपि संसूच्यते। वर्तमानां विषमां स्थितिं समीक्ष्य बेंजामिन नेतन्याहू इत्येतेन तत्र इज़राइल देशे आपत्कालिकात् उपवेशनात् पश्चात् युद्धस्थितेः घोषणा कृता। तावत् भारतं समेत्य अन्यैः अपि देशैः हमास इत्येतेन उत्पादिताम् ईदृशीम् उत्पातमयीम् आतङ्कस्थितिम् आलक्ष्य एतस्य सङ्घटनस्य भर्त्सना कृता। अद्य तावत् एनं विषयमाधृत्य संयुक्तराष्ट्रस्य सुरक्षापरिषदः विशिष्टं चर्चासत्रानुष्ठानं स्यात् इति अवधेयार्हतां भजते। इज़राइल देशे हमास इत्यस्य आक्रमणात् पश्चात् भारतेन इज़राइल देशे निवसद्भ्यः स्वनागरिकेभ्यः परामर्शपत्रं प्रवर्तितम् अस्ति। एतदनुसारेण स्थानीय प्रशासनस्य निर्देशानाम् अनुसरणं कर्तुं परामर्शः प्रदत्तः अस्ति। भारतीयाः अनावश्यकगमनागमनं परिहरन्तु, सुरक्षितस्थानानां समीपे एव तिष्ठन्तु इत्यपि अत्र लिखितं गतम्। इज़राइल होम फ्रंट कमांड इत्यस्य अंतर्जालपटल माध्यमेन सूचनाम् आप्तुमपि भारतीयाः नागरिकाः परामृष्टाः सन्ति। एतदतिरिक्तं कस्मिंश्चिदपि आपत्काले इज़राइल देशस्थेन भारतीय दूतावासेन सह संपर्क स्थापनाय अपि अत्र उक्तमस्ति। ध्यातव्यम् अस्ति एतत् यत् भारतीय प्रशासनस्य अनुमानानुसारं तत्र इज़राइल देशे प्रायः
18,000 अधिकाः भारतीय नागरिकाः भवेयुः येषु हीरकव्यापारिणः सूचना प्रौद्योगिकी क्षेत्र सम्बद्धाः व्यावसायिकाः छात्राः च देशभक्ति वीरता साहसादम्य शौर्यस्य प्रतीकभूतायाः भारतीय वायुसेनायाः अद्य 91वां स्थापना दिवसः अस्ति। अत्रावसरे प्रयागराजे वायवीयं प्रदर्शनम् आयोजितं स्यात्। सारंगोदग्रयानम् अथ सूर्यकिरणाख्यम् एरोबेटिक इत्येतत् दलं प्रथमं तावत् संगमगगने स्वीयं प्रदर्शनं कुर्यात्। एतस्मिन् वायवीये प्रदर्शने चेतक, चिनुक, डकोटा, तेजस, मिराज, सुखोई 30, मिग 21 इत्येतन्निभानि योद्धृविमानानि स्वीयम् अद्भुतं वायवीयं वैभवं जगतः सम्मुखं प्रदर्शयेयुः। सममेव मिग 21 इत्येतस्य योद्धृविमानं पुनः नैव प्रयोगार्थम् इति आधिकारिकम् उद्घोषणमपि अत्र भवेत्। एतस्मिन् ऐतिहासिके अवसरे वायुसेनाप्रमुखः एयर चीफ मार्शल VR चौधरी वायुसेनायाः नूतनध्वजस्य अनावरणं कुर्यात्। एषः ध्वजः वायुसेनायाः मूल्यानि सुष्ठुरीत्या परिलक्षयति। सिक्किम राज्यापदा प्रबंधन प्राधिकरणेन कथितं यत् राज्ये जलप्लव कारणेन मृतकानां संख्या समेध्य 30 संजाता इति। अत्र भारतीय सेनायाः नवसैनिकाः अपि सम्मिलिताः सन्ति। प्राधिकरणेन उक्तं यत् 81 जनाः साम्प्रतमपि विलुप्ताः सन्ति। अवधेयास्पदमस्ति यत् सिक्किम राज्ये लोहनाक सरोवरे हिमशैलस्य द्रवीभूततावशात् अक्टूबर मासस्य 4 दिनांके तिस्ता नद्याम् अकस्मादेव जलौघस्थितिः समुत्पन्ना आसीत्। जलौघे आहत्य 20-30,000 आवासाः क्षतिग्रस्ताः जाताः। तावत् सहायतादलेन तत्र भूयोपि 2,500 जनाः परित्राताः। एतदतिरिच्य जलौघकारणेन तत्र 26 जनाः व्रणिताः अपि जाताः सन्ति। तावत् सिक्किम राज्यस्य मुख्यमंत्री प्रेम सिंह तमांग इत्यसौ गतदिने मंगन जनपदस्य नागास्थले जलौघ दुष्प्रभावितानि क्षेत्राणि निरीक्षितवान्। सः सहायता शिविराणि गत्वा सहायता व्यवस्थामपि निरीक्षितवान्, यत्र प्रायः 200+ जनाः आश्रयणं प्राप्नुवन्ति। तत्रैव रक्षामंत्री राजनाथ सिंहः सिक्किम राज्ये जलौघ कारणेन 8 समेत्य मृत्युंगतान् जनान् प्रति दुःखं व्यक्तवान्। एकस्मिन् सामाजिक संजाल संदेशे सः लिखितवान् यत् देशस्य सेवायां अग्रिम क्षेत्रे स्थितानां सैनिकानां राष्ट्रसेवा बलिदानं च न कदापि विस्मर्तुं शक्यते। अधुना अल्पविरामस्य कालः, अल्पविरामानन्तरं पुनः मिलामः। मैं कह जी सब जानते हैं, जहां दिखे मारियो अपना समझ के खा लियो। पुनरपि स्वागतम समेषां। तंजानिया देशस्य राष्ट्रपति पदासीना सामिया सुलुहु हसन इत्यसौ अद्य आरभ्य दिनद्वयात्मिकीं भारत यात्रां विधातुं सिद्धा। एतस्मिन् क्रमे सा राष्ट्रपति पदासीनां द्रौपदी मुर्मुवर्यां सम्मिलेत। राष्ट्रपति भवने तस्याः औपचारिकं स्वागतानुष्ठानमपि समुपकल्पितं स्यात्। एतेन सह तंजानिया देशस्य राष्ट्रपतिः प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिल्य द्विपाक्षिकवार्तामपि अनुष्ठीयात्। तंजानिया देशस्य राष्ट्रपतेः एषा यात्रा भारतेन सह तंजानिया देशस्य ऐतिहासिकं मैत्रीपूर्णं च सम्बन्धम् अधिकं दृढं कुर्यात् इति आशास्यते। वस्तु सेवाकर परिषदः 50वां उपवेशनात् पश्चात् केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या अवदत् यत् वस्तु सेवाकर प्रार्थनीय न्यायाधिकरणस्य संघटनपरः निर्णयः पूर्वमेव गृहीतः आसीत्। तावत् ह्यः परिषद् अस्य न्यायाधिकरणस्य अध्यक्षस्य सदस्यानां च नियुक्तेः विषये महत्वपूर्णं निर्णयं कृतवती अस्ति। एतस्य अध्यक्षस्य सदस्यानां च कार्यकालः वयसः 70 वर्षावधिं यावत् भविष्यति इति निर्णयः अत्र विशेषतः जातः। अवधेयास्पदम् अस्ति एतत् यत् पूर्वम् एतदर्थं कार्यकालः 67 वर्षाणि इति निर्धारितम् आसीत्। निर्मला सीतारमणवर्या अवदत् यत् श्री अन्न इत्येतेषां संवर्धनं विधातुं वस्तुसेवाकर परिषद् निर्णीतवती यत् चूर्णकादिषु यदि प्रतिशतं 70मितं श्री अन्न इत्येतत् सम्मिलितम् अवाप्तं स्यात् तदा तत्तत् चूर्णविशेषमालक्ष्य न कथमपि वस्तुसेवाकरः प्रवर्तितः स्यात् इति।
बेंगलुरुनगरस्य अट्टिबेले स्थले शनिवासरे एकस्मिन् आग्नेयक्रीडनकहट्टे अग्निकाण्डं दुरापन्नं येन त्रयोदश श्रमिकाः मृताः। सूचनानुसारं क्रीडनकानां संग्रहणप्रक्रियावधौ अग्निकाण्डं प्रदीप्तम् अथ सहसा एव भीषणरूपं प्राप्तम्। दुर्घटनास्थलं प्राप्य अग्निशमनविभागेन अग्निकाण्डं नियन्त्रितम्। दुर्घटनास्थलस्य निरीक्षणानन्तरं आग्नेयक्रीडनकहट्टस्य अभ्यन्तरे बहिः च मृतकाः दृष्टिङ्गताः। ध्येयास्पदमस्ति यत् आग्नेयक्रीडनकहट्टे तत्र प्रायः पञ्चकोटिमूल्यानाम् आग्नेयक्रीडनकानां भण्डारणम् आसीत्। कर्णाटकप्रशासनेन मृतकानां परिजनेभ्यः पञ्चलक्षमूल्यात्मकं सहायराशिप्रदानम् उद्घोषितम्। सहैव राज्यप्रशासनेन दुर्घटनायाः अन्वीक्षणादेशः अपि प्रदत्तः अस्ति। चीनदेशस्य हांगझू स्थले आयोज्यमानानां एशिया खेलानां अद्य समापनं भवेत्। एशिया खेलानां प्रवर्तमाने संस्करणे भारतेन स्वीयं श्रेष्ठं प्रदर्शनं समाचरितम्। एशिया क्रीडासु भारतेन 28 स्वर्णपदकानि समेत्य 70+ समर्ज्य इतिहासः रचितः। एशिया प्रतियोगितासु भारतस्य सर्वोत्कृष्टम् एतत् प्रदर्शनम् अस्ति। शनिवासरे तावत् अद्भुतं प्रदर्शनं समाचरत् भारतं 6 4 अथ कांस्य पदकद्वयं समेत्य 12 समर्जने सफलताम् अधिगतवत्। अन्ताराष्ट्रिय क्रिकेट परिषदः विश्वचषक प्रतियोगितायाम् अद्य भारतस्य साम्मुख्यम् आस्ट्रेलिया दल विरुद्धं भवेत्। चेन्नईनगरस्य क्रीडाङ्गणे अद्य भारतीयं दलं विश्वचषक प्रतियोगितायाः कृते अवतरेत्। ह्यः तावत् बांग्लादेशेन अफगानिस्तानदलम् अथ दक्षिणाफ्रिकादलेन श्रीलंकादलं पराजित्य स्वस्वाभियानस्य विजयेन समं समारम्भः कृतः आसीत्। प्रियवीक्षकाः वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणं सद्यः एव भवन्तः द्रष्टुं शक्नुवन्ति। सर्वे भवन्तु सुखिनः इत्येतदेव वचनं भारतीय योग संस्थानस्य अस्ति प्रेरणाधार रूपम्। जना सोनेट हाइकु इत्यादि कवितां स्मरन्ति न वा स्मरन्ति, परन्तु एतेषां कवीनां छन्दो वैविध्ययुक्तानां कवितानां स्मरणं सर्वेषां संस्कृतज्ञानां मुखे वरीवर्ति एव। नमस्ते तपो एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।